అథర్వవేద పారాయణం 13వ రోజు 3111వ మంత్రం నుండి మొదలుకొని ఆహుతిస్తాము. అందరూ స్వాహాకారం చెప్పండి, మాట్లాడకండి, దిక్కులు చూడకండి, నవ్వకండి. బాలన గారు సీనియర్, ఇవన్నీ నేను చెప్పట్లేదు, ఈ శాస్త్రాల్లో ఉందని చెప్తున్నాను. నేను సొంతంగా కల్పించి ఏం చెప్పట్లేదు. ఏకాగ్రత అని చెప్పారు. తపస్సు అంటే ఇంకా అందరికీ తెలిసింది అడవిలో పోయి కూర్చోవడం అని. అడవిలో కాదు, యజ్ఞమే తపస్సు. ఇప్పుడు యజ్ఞములో మనము పరిపూర్ణంగా అంకితమై చేస్తే ఆ సంస్కారం మనసు మీద పడుతుంది పరిపూర్ణంగా. లేకపోతే ఏంటంటే త్వరగా ఫోటో సరిగ్గా లేదనుకోండి, తీసేది కెమెరా దుమ్ము ఉంటే ఫోటో కూడా మస్తు పడుతుంది అంతే. కాబట్టి అందరూ కూడా ఏకాగ్రంగా స్వాహాకారం చెప్తూ ఆహుతులు సమర్పించండి. ఓం ప్రాణాయ నమో యస్య సర్వమిదం వశే యో భూతా సర్వస్యేశ్వరో యస్మిన్ సర్వం ప్రతిష్ఠితం స్వాహా. ఓం నమస్తే ప్రాణకందాయ నమస్తే సనయిత్నమే నమస్తే ప్రాణవిద్యుతే నమస్తే ప్రాణవర్షతే స్వాహా. ఓం యత్ప్రాణసనయిత్నునాభిగంధత్యోషధీః ప్రదీయంతే గర్భాందదతేతో బహ్వీర్విధాయంతే స్వాహా. ఓం యత్ప్రాణరుతాభాగతేభిగంధత్యోషధీః సర్వం తదా ప్రమోదతే యత్కించ భూమ్యామధి. ఓం యదా ప్రాణో అభ్యవర్షి వర్షేణ పృథివీమహి పశవస్తత్ర మోదంతే మహో వైనో భవిష్యతి. ఓం అభివృష్టావోషధయా ప్రాణేన సమవాదినన్ ఆయుర్వైనా భ్రాతీతర సర్వానాసురభీరకః. ఓం నమస్తే అస్వాయతే నమో అస్తు పరాయతే నమస్తే ప్రాణతిష్ఠత ఆసీనాయోతతే నమః. ఓం నమస్తే ప్రాణతే నమో స్మహానతే పరాచీనాయతే నమః ప్రతిచీనాయతే నమః సర్వస్వైత ఇదం నమః. ఓం యాతే ప్రాణప్రియాతనో యోతే ప్రాణప్రేయసి అథో యద్భేషజం తవ తస్య నో దేహి జీవసే. ఓం ప్రాణప్రజానువస్తే పితా పుత్రమివ ప్రియం ప్రాణో సర్వస్యేశ్వరో యచ్చ ప్రాణదియచ్చన. ఓం ప్రాణో మృత్యో ప్రాణస్తక్మా ప్రాణం దైవా ఉపాసతే ప్రాణో సత్యవాదినముత్తమే లోకాదధత్. ఓం ప్రాణో విరాట్ ప్రాణో దేశ్రీ ప్రాణం సర్వ ఉపాసతే ప్రాణో సూర్యశ్చంద్రమాః ప్రాణమాహో ప్రజాపతిం. ఓం ప్రాణాపానో వ్రీహి యవామగడ్వాన్ ప్రాణ ఉచ్యతే యవేహ ప్రాణ ఆహితో పానో వ్రీహిరుచ్యతే. ఓం అపానతి పురుషో గర్భే అంతరా యదా త్వం ప్రాణజిన్వస్య దశమాయతే పునః. ఓం ప్రాణమాహుర్మాతరిష్వాణం వాతోః ప్రాణ ఉచ్యతే ప్రాణేః భూతం భవ్యం చ ప్రాణే సర్వం ప్రతిష్ఠితం. ఓం ఆధర్వణీరాంగిరసి దైవీర్మనుష్యజావుత ఓషధయ ప్రజాయంతే యదా త్వం ప్రాణజిన్వసి. ఓం యదా ప్రాణో అభ్యవర్షి వర్షేణ పృథివీమహి ఓషధయ ప్రజాయంతే ధోయాః కాశ్యవీరుధః. ఓం యస్తే ప్రాణేదం
प्रतिष्ठितः सर्वे तस्मै बलिं हरा नमुष्मिन् लोकमुत्तमे ॐ यथा प्राणपरिहृतस्तुभ्यं सर्वाः प्रजा इमाः एवा तस्मै बलिं हरान्यस्त्वा शृण्वत्सुश्रवः ॐ अन्तर्गतः प्रचरति देवता स्वाभूतो भूता समुजायते पुनः स भूतो भव्यं भविष्यत्पिता पुत्रं प्रविवेशा शचीभिः ॐ एकां पादं नोत्थितति सलिलाद्धं समुच्चरन् यदङ्गसमुच्छिदेनैवाद्यनश्वस्यान्नरात्रीनास्यान्यमुच्ये कदाचन ॐ अष्टाचक्रं वर्तत एकनेमि सहस्राक्षरं प्रपुरो निपश्च अर्धेन विश्वं भुवनं जजान यदस्यार्थं कथमासकेतुः ॐ यो अस्य विश्वजन्मन ईशे विश्वस्य चेष्टतः अन्येषु क्षिप्रधन्वने तस्मै प्राणनमोऽस्तु ते ॐ यो अस्य सर्वजन्मन ईशे सर्वस्य चेष्टतः अतन्द्रो ब्रह्मणा धीरा प्राणो मानुतिष्ठतो ॐ ऊर्ध्वा सुप्तेषु जागारननुतिर्यं निपद्यते न सुप्तमस्य सुप्तेष्वनुशुश्राव कश्चन ॐ प्राणमामत्पर्यावृतो न मदन्यो भविष्यसि अपां गर्भमिव जीवसे प्राणबध्नामि त्वामयि ॐ ब्रह्मचारी शरति रोदसी उभे तस्मिन् देवाः सम्मनसो भवन्ति सदाधार पृथिवीं दिवं च स आचार्यं तपसा बिभर्ति ॐ ब्रह्मचारिणं पितरो देवगणाः पृथक् देवा अनुसयन्ति सर्वे गन्धर्वायेन मन्वायं त्रयस्त्रिंशत्त्रिशताः षट्सहस्राः सर्वान् स देवान् तपसा बिभर्ति ॐ आचार्य उपनयमानो ब्रह्मचारिणं कृणुते गर्भमन्तः तं रास्तिस्तिस्र उदरे विभक्ति तं जातं द्रष्टुमभिसंयन्ति देवाः ॐ इयं समिपृथिवी ज्योतियोतान्तरिक्षं समिधा पुनाति ब्रह्मचारी समिधा मेखलया शमेन लोकान् तपसा बिभर्ति ॐ पूर्वो जातो ब्रह्मणो ब्रह्मचारी घर्मं वसानस्तपसोदतिष्ठ तस्माज्जातं ब्राह्मणं ब्रह्मज्येष्ठं देवाश्च सर्वे अमृतेन साकम् ॐ ब्रह्मचार्येति समिधा समिद्धः कृष्णं वसानो दीक्षितो दीर्घश्मश्रुः स सद्ययेति पूर्वस्मादुत्तरं समुद्रं लोकान् संगृभ्य मुहुराचरिक्रन् ॐ ब्रह्मचारी जनयन् ब्रह्मापो लोकं प्रजापतिं परमेष्ठिनं विराजौ गर्भो भूत्वा मृतस्य योनामिन्द्रोः भूत्वा सुरांस्ततर्ह ॐ आचार्यस्तदक्षणभसि उभे इमे उर्वी गम्भीरे पृथिवीं दिवं च ते रक्षति तपसा ब्रह्मचारी तस्मिन् देवाः सम्मनसो भवन्ति ॐ इमां भूमिं पृथिवीं ब्रह्मचारी भिक्षामाजभार प्रथमो दिवं च ते कृत्वा समिधामुपास्ते तयोरार्पिता भुवनानि विश्वा ॐ अर्वागन्या परो अन्यो दिवस्पृष्टान् गुहानि दीनिहितो ब्राह्मणस्य तौ रक्षति तपसा ब्रह्मचारी तत्केवल
वसीयन्तरे मे तयोः शयन्ते रश्मयोऽधिदृढासानातिष्ठति तपसा ब्रह्मचारी ॐ अभिक्रन्दन् स्तनयन्नरुणाशितिङ्गो बृहच्छेपोऽनुभूमौ जभार ब्रह्मचारी सिञ्चति सानो रेता पृथिव्यां तेन जीवन्ति प्रतिशतस्रः ॐ अग्ने सूर्ये चन्द्रमसि मातरिष्वन् ब्रह्मचार्यप्सु सवितमादधाति तासामर्चीषि मृतगर्भे चरन्ति तासामाजं पुरुषो वर्षमापः ॐ आचार्यो मृत्युर्वरुणः सोमवोषधयः पयः धीमूता आसन् सत्त्वा नस्तैरिदं स्वराभृतम् ॐ अमाभृतं कृणुते केवलमाचार्यो भूत्वा वरुणो यद्यदैच्छत् प्रजापतो तद्ब्रह्मचारी प्रायच्छत् स्वान्मित्रो अध्यात्मनः ॐ आचार्यो ब्रह्मचारी प्रजापतिः प्रजापतिर्विराजति विराडिन्द्रो भवद्वशी ॐ ब्रह्मचर्येण तपसा राजा राष्ट्रं विरक्षति आचार्यो ब्रह्मचर्येण ब्रह्मचारिणमिच्छते ॐ ब्रह्मचर्येण कन्या युवानं विन्दते पतिम् अनड्वान् ब्रह्मचर्येणाश्वोभासं जिगीर्षति ॐ ब्रह्मचर्येण तपसा देवा मृत्युमुपाभ्रत इन्द्रो ब्रह्मचर्येण देवेभ्यः स्वराभरत् ॐ ओषधयो भूतभव्यमहोरात्रे वनस्पतिः संवत्सरः सहर्तुभिस्ते दाता ब्रह्मचारिणः ॐ दिव्याः पशव आरण्या ग्राम्याश्च ये अपक्षाः पक्षिणश्च ये ते जाताः ब्रह्मचारिणः ॐ मृधक् सर्वे प्राजापत्याः प्राणानात्मसु बिभ्रति तां सर्वान् ब्रह्म रक्षति ब्रह्मचारिण्याभृतम् ॐ देवानामेतत्परिशोधमनभ्यारूढं चरति रोचमानं तस्माज्जातं ब्राह्मणं ब्रह्मज्येष्ठं देवाश्च सर्वे अमृतेन साकम् ॐ ब्रह्मचारी ब्रह्मभ्राजद्विभर्ति तस्मिन् देवाधिविश्वे समोताः प्राणापानो जनयन्नाज्ञानं वाचं मनो हृदयं ब्रह्ममेधाम् ॐ चक्षुश्रोत्रं यशो अस्मासु देह्यन्नं रेतो लोहितमुदरं स्वाहा ॐ तानि कल्पद्ब्रह्मचारी सलिलस्य पृष्ठे तपोदिष्टप्यमाना समुद्रे सस्नातो बभ्रो पिङ्गला पृथिव्यां बहुरोचते ॐ अग्निं ब्रूमो वनस्पतिनोषधीरतवीरुतः इन्द्रं बृहस्पतिं सूर्यं तेनो मुञ्चन्त्वं हसः ॐ ब्रूमो राजानं वरुणं मित्रं विष्णुमघो भगम् अंशं विवस्वन्तं रोमस्तेनो मुञ्चन्त्वं हसः ॐ लोमो देवं सवितारं धातारमुदपोषणं त्वष्टारमग्र्यं रोमस्तेनो मुञ्चन्त्वं हसः ॐ गन्धर्वाप्सरसो भ्रूमो अश्विना ब्रह्मणस्पतिम् अर्यमानामयो देवस्तेनो मुञ्चन्त्वं हसः ॐ अहोरात्रे इदं
ब्रूमा सूर्याचन्द्रमसावुभा विश्वानादित्यान् ब्रूमस्तेनो मुञ्चन् त्वं हसः ॐ वातं ब्रूमपर्जन्यमन्तरिक्षमधो दिशः आशाच सर्वा ब्रूमस्तेनो मुञ्चन् त्वं हसः ॐ मुञ्चन्तु माशपत्यादहो रात्रे अतो उषाः सोमो मा देवो मुञ्चन्तु यवाहश्चन्द्रमा इति ॐ पार्थिवा दिव्याः पशव आरण्यावुतये मृगाः शकुन्तान् पक्षिणो ब्रूमस्तेनो मुञ्चन् त्वं हसः ॐ भवा शर्वामिदं ब्रूमो रुद्रं पशुपरिचयः ईशूर्या येषां संविद्मतानः सन्तु सदा शिवाः ॐ दिवं ब्रूमो नक्षत्राणि भूमिरक्षाणि पर्वतान् समुद्रानद्यो येषां तास्तेनो मुञ्चन् त्वं हसः ॐ सप्तर्षिर्वा इदं ब्रूमोपो देवीः प्रजापतिं पितॄन् यमशेषान् ब्रूमस्तेनो मुञ्चन् त्वं हसः ॐ ये देवादिविशतो अन्तरिक्षसदर्शये पृथिव्यां शक्राये श्रीशास्तेनो मुञ्चन् त्वं हसः ॐ आदित्या रुद्रा वसवो दिवि देवा धर्वाणः आङ्गिरसो मरीषिणस्तेनो मुञ्चन् त्वं हसः स्वाहा ॐ यज्ञं ब्रूमो यजमानं सामानि भेषजा यजुंषि होत्रा ब्रूमस्तेनो मुञ्चन् त्वं हसः ॐ पञ्चराजानि विरुधां सोमश्रेष्ठानि ब्रूमः दर्भो भङ्गो यवसहस्तेनो मुञ्चन् त्वं हसः ॐ मरायां ब्रूमो रक्षांसि सर्वान् पुण्यजनान् पितॄन् मृत्योरेकशतं ब्रूमस्तेनो मुञ्चन् त्वं हसः स्वाहा ऋतून् ब्रूम ऋतुपतीनाथवानुदहायनान् समाह संवत्सरान् मासांस्तेनो मुञ्चन् त्वं हसः ॐ ये तदेवा दक्षिणता पश्चात्प्राच्यमुलेत पुरस्तादुत्तराच्छक्रायिषे देवाः समेत्य तेनो मुञ्चन् त्वं हसः ॐ विश्वां देवानिदं ब्रूमा सत्यसन्धानमृतावृतः विश्वाभिपत्नीभिः सा तेनो मुञ्चन् त्वं हसः ॐ सर्वान् देवानिदं ब्रूमा सत्यसन्धानमृतावृतः सर्वाभिपत्नीभिः सा तेनो मुञ्चन् त्वं हसः ॐ भूतं ब्रूमो भूतपतिं भूतानामुदयो वशी भूतानि सर्वा सङ्गत्य तेनो मुञ्चन् त्वं हसः ॐ या देवीः पञ्चप्रदिशो ये देवा द्वादशत्तवः संवत्सरस्य ये दंशास्तेन सन्तु सदा शिवाः ॐ यन्मातलीरतलीरमृतं वेद भेषजं तदिन्द्रो अप्सु प्रावेशयत्तगापो दत्तभेषजम् ॐ उच्छिष्टेनापरूपं प्रोच्छिष्टे लोकाहितः उच्छिष्ट इन्द्रश्चाग्निश्च विश्वमन्ता समाहितम् ॐ उच्छिष्टे द्यावा पृथिवी विश्वं भूतं समाहितम् आपः समुद्र उच्छिष्टे चन्द्रमा वाताहितः ॐ सन्नुच्छिष्टे असंष्टो
सहस्रोदश नाभिमिव सर्वतः चक्रमुचिषे देवताः श्रिताः ॐ रुक्सामयनुरुच्चिष्ट उद्गीता प्रस्तुतं स्तुतं हिंकारमुच्चिष्टे स्वर साम्नो मेडिश्च तन्मयी ॐ ऐन्द्राग्यं पावमानं महानाम्नीर्महाव्रतम् उच्छिष्टे यज्ञस्याङ्गान्यन्तर्गर्भ इव मातरी ॐ राजसूयं वाजपेयमग्निष्टोमस्तदध्वरः अर्काश्वमेधा उच्छिष्टे जीवबर्हिर्मधितमः स्वाहा ॐ अज्ञादेयमधो दीक्षा कामप्रश्चन्दसासः उत्सन्नायज्ञाः सत्राण्युच्छिष्टेऽधि समाहिताः ॐ अग्निहोत्रं च श्रद्धा च वषट्कारो व्रतं तपः दक्षिणेष्टं पूर्तं चोच्छिष्टेऽधि समाहिताः ॐ एकरात्रो द्विरात्रः सत्याग्निः प्रक्रियुक्तः ओतं नीतमुच्छिष्टे यज्ञस्यानो निविद्यया ॐ चतुरात्रा पञ्चरात्रा षड्रात्रश्चोभया सह षोडशी सप्तरात्रश्चोच्छिष्टा जज्जिरे सर्वे ये यज्ञा अमृतेहिताः ॐ प्रतिमारो निधनं विश्वदिच्छाभिजिच्चयः स्थापनादिरात्रा उच्छिष्टे द्वादशाहोऽपि तन्मयी ॐ सोमृता सन्नति क्षेमा सदोजामृतं सह उच्छिष्टे सर्वे प्रत्यञ्च कामाः कामेन तातृपुः ॐ नवभूमि समुद्रामुच्छिष्टे दिश्रितादिवः आसूर्यो भात्युच्छिष्टे होरात्रे अपि तन्मयी स्वाहा उपहव्यं विशोभन्तं ये च यज्ञा गुहाहिताः बिभर्ति भर्ता विश्वस्योच्छिष्टो जनितोऽपिता ॐ पिता जनितुरुच्छिष्टो सोः पौत्रपितामहः सक्षीयति विश्वस्येषानो वृषा भूम्यामतिभ्यः स्वाहा ॐ मृतं सत्यं तपो राष्ट्रं श्रमो धर्मश्च कर्म च भूतं भविष्यदुच्छिष्टे वीर्यं लक्ष्मीर्बलं बले ॐ समृद्धिरोध आकूति क्षत्रं राष्ट्रं षडुर्यः संवत्सरोऽध्युच्छिष्ट इळा प्रैषाग्रहा हविः ॐ चतुर्होतार आप्रियश्चातुर्मास्यानि निविदः उच्छिष्टे यज्ञाः होत्राः पशुबन्धास्तदिष्टयः ॐ अर्धमासाश्च मासाश्चात्तवा ऋतुभिः सह उच्छिष्टे घोषिणीरवासनयज्ञोषुतिर्मही ॐ शर्कराः सिगताः स्मानवोषधयो विरुधस्तृण अभ्राणि विद्युतो वर्षमुच्छिष्टे संश्रिता ॐ राधिद्राप्ति समाप्तिर्व्याप्तिर्महये धतुः अत्याप्तिरुच्छिष्टे भूतिश्चाहिता निहिताहिता ॐ यच्च प्राणति प्राणेन यच्च पश्यति चक्षुषा उच्छिष्टा जज्जिरे सर्वे दिवि देवादिविश्रितः ॐ वृथा सामानि छन्दांसि पुराणं यजुषा सह उच्छिष्टा जज्जिरे सर्वे दिवि देवादिविश्रितः ॐ प्राणापानौ चक्षुश्रोत्रमक्षितिष्टक्षितिष्टया
उच्छिष्टायज्ञिरे सर्वे दिवि देवादिविश्रितः ॐ आनन्दामोदा प्रमुदो विमोदमुदश्चये उच्छिष्टायज्ञिरे सर्वे दिवि देवादिविश्रितः ॐ देवाः पितरो मनुष्या गन्धर्वाप्सरश्चये उच्छिष्टायज्ञिरे सर्वे दिवि देवादिविश्रितः ॐ यन्मन्योज्जायामावहत् सङ्कल्पस्य गृहादि क आसञ्जन्याः केवलाः कौशेषवरो भवन् ॐ नभश्चैवास्तां कर्म चान्तर्महत्यर्णवे क आसञ्जन्यास्ते वरा ब्रह्मज्येष्ठवरो भवन् ॐ दशसाकमजायन्त देवा देवेभ्यः पुरा यो वैतान् विद्यात् प्रत्यक्षं सवाहर्यमहद्वदेत् ॐ प्राणापानौ चक्षुश्रोत्रमक्षितिश्चक्षितिश्चया व्यानो दानौ वाङ्मनस्तेवा आहुतिमावहन् ॐ अजाता अससन्नतरोधो धाता बृहस्पतिः इन्द्राग्नी अश्विना तर्हि गन्धे ज्येष्ठमुपासत ॐ तपश्चैवासां कर्म चान्तर्महत्यर्णवे तपोह यज्ञे कर्मणसत्ये ज्येष्ठमुपासत ॐ एतासि भूमि पूर्वायामद्घातयद्विदुः यो वैतां विद्यानामधासवन्येत पुराणवित् ॐ कुत इन्द्र कुत सोम कुतो अग्निरजायत कुत स्पष्टा समभवत् कुतो धाता जायत ॐ इन्द्रादिन्द्र सोमा सोमो अग्निरग्निरजायत त्वष्टा यज्ञे त्वष्टुर्धाता धाता जायत ॐ एतासं दश जाता देवा देवेभ्यः पुरा पुत्रेभ्यो लोकं नत्वा कस्मिंस्ते लोकासते ॐ यदा केशानस्ति साममांसं मज्जानमाभरत् शरीरं कृत्वा पादवक्त्रं लोकमनुप्राविशत् ॐ कुतः केशान् कुतः स्राव कुतो अस्तीन्याभरत् अङ्गापर्वाणि मज्जानं गोमांसं कुतः आभरत् ॐ संसिचो नाम ते देवा ये सम्भारान् साभरन् सर्वं संशिष्यमत्यं देवाः पुरुषमाविशन् ॐ भूरूपादावष्टिवन्तो शिरोहस्तावतो मुखं पृष्टिर्भर्जह्ये पार्श्वे कस्तत्समधादृशी ॐ शिरोहस्तावतो मुखं जिह्वां ग्रीवाशकीकसाः त्वचा प्रावृत्य सर्वं तत्सन्धासमदधान्महि ॐ यत्तच्छरीरमशयः सन्धया संहितं महत् येनेदमद्य रोचते गो अस्मिन् वर्णमाभरत् ॐ सर्वे देवा उपाधिक्षं तदजानाद्वधूसतैः ईशावसस्य या जाया सास्मिन् वर्णमाभरत् ॐ यदा वष्टाव्यतृणत्पिता त्वष्टुर्यमुत्तरः गृहं कृत्वा मध्यं देवाः पुरुषमाविशन् ॐ स्वप्नो वै तन्निर्वृति पाप्मानो नाम देवताः जरा फालत्यं फालित्यं शरीरमनुप्राविशन्
अमृतं रुचिनं सत्यं यज्जो यशो बृहत् बलं च क्षत्रमोदं च शरीरमनुप्राविशन् ॐ भूतिश्च वाभूतिश्च रातयो रातयश्च याः क्षुधश्च सर्वा सृष्टाश्च शरीरमनुप्राविशन् ॐ निन्दाश्च वानिन्दाश्च यच्च हन्तेति नेति च शरीरं श्रद्धारक्षिणा श्रद्धा चानुप्राविशन् ॐ विद्याश्च वाविद्याश्च यच्चान्यदुपदेश्यं शरीरं ब्रह्म प्राविशद्रुचा सामानतो ययुः ॐ आनन्दामोदाः रुद्रो भीमोदमुदश्चये असो नरिष्टा नृत्तानि शरीरमनुप्राविशन् ॐ आलाभाश्च प्रलाभाश्च हीलापलश्चये शरीरं सर्वे प्राविशन्नायुजा प्रयुजो युजः ॐ प्राणापानो चक्षुश्रोत्रमक्षिदिश्चक्षिदिश्चया ज्ञानो दानो वाङ्मना शरीरेण तयीयन्ते ॐ आशिषश्च प्रशिषश्च संशिशो विशिषश्च याः चित्तानि सर्वे संकल्पाः शरीरमनुप्राविशन् ॐ आस्यैश्च वास्यैश्च पर्णाः कृपणाश्च याः गुह्याः शुक्रासोला अपस्ता बीभत्सा वसादयन् ॐ अस्ति कृत्वा समिधं तदष्टापो असादयन् रेदा कृत्वा जं देवाः पुरुषमाविशन् स्वाहा ॐ यापो याश्च देवताया विराट्ब्रह्मणा सह शरीरं ब्रह्म पाविशत् शरीरेति प्रजापतिः ॐ सूर्यश्चक्षुर्वातः प्राणं पुरुषस्य विभेदिने अदास्येतरमात्मानं देवाः प्रायच्छन्नये ॐ अस्माद् वै विद्वान् पुरुषमिदं ब्रह्मेति मन्यते सर्वाभ्यस्मिन् देवता गावो ज्येष्ठ निवासते ॐ प्रथमेन प्रमाणेन त्रेधा विश्वं विगच्छति अध एकेन गच्छत्यदएकेन गच्छति हैकेन निषेवते ॐ अप्सुस्तीमासु वृद्धासु शरीरमन्तराहितं तस्मिन् च वोऽभ्यन्तरा तस्मात् च वोऽध्युच्यते ॐ ये बाहवो या इषवो धन्वनां वीर्याणि च असीन्वरुषोणायुधं चित्ता गोतं च यद्धृति सर्वं तदर्भुते त्वममित्रेभ्यो दृशे गुरुरारांश प्रदर्शय ॐ उत्तिष्ठत संनह्यत्वं मित्रादेव जनायूयं सन्दृष्टा गुप्ता वसन्तु यानो मित्राण्यर्बुदे ॐ उत्तिष्ठतमारभेतामारानसन्धानाभ्याम् अमित्राणां सेना अभिदत्तमर्बुदे ॐ अर्बुदिर्नाम यो देव ईशानस्य न्यर्बुदिः याभ्यामन्तरिक्षमावृतमियं च पृथिवीमहि ॐ अर्बुदिर्नाम यो देव ईशानस्य न्यर्बुदिः याभ्यामन्तरिक्षमावृतमियं च पृथिवीमहि ताभ्यामिन्द्रमेधिभ्यामहं जितमन्येमि सेनया ॐ उत्तिष्ठत्वं देवजनार्बुदे सेनया सह भञ्जन्नमित्राणां सेनां भोगे विपरिवारय
ॐ सप्तजातान्यर्भुरभुराराणां समीक्षयन् ते विश्वमाजे उते सर्वैरुत्तिष्ठ सेनया ॐ प्रतिघ्नानाश्रुमुखे कृतुकर्णे चक्रोशतो विकेशी पुरुषे हते रदितो अर्बुदे तव ॐ संकर्षन्ति करोकरं मनसा पुत्रमिच्छन्ति पतिं भ्रातरमासां रदिते अर्बुदे तव ॐ अलिग्लभाजाष्टमदा वृद्धाः शेनाः पतक्त्रिनः वांशाः शुनयस्वरूप्यन्तमित्रेषु समीक्षयन् रदिते अर्बुदे तव ॐ अतो सर्वं शापदं मक्षिका तृप्यतु कृमिः पौरुषेयेति कनुपे रदिते अर्बुदे तव ॐ गृह्णीतं संबृहतं प्राणापानान्यर्बुदे निवासा घोषा संयन्त्वमित्रेषु समीक्षयन् रदिते अर्बुदे तव ॐ यद्वेपयसं विदन्तां भियामित्रां संसृज उरुग्राहैर्भावङ्गैर्विद्यामित्राण्यर्बुदे ॐ मुह्यन्त्वेषां बाहवश्चित्ताभूतं च यद्रुधि महिषामुच्येषि किञ्चन रदिते अर्बुदे तव ॐ प्रतिघ्नानाः सम्भावन्तो रपटोरौवाघ्नानाः अधारिणीर्विकेशो रुदत्या पुरुषे हते रदिते अर्बुदे तव स्वाहा ॐ शन्वती सरसोरूपकाहुतार्बुदे अन्तापात्रे निहतं विषां दुर्निहितैषीं सर्वास्तार्बुदे त्वममित्रेभ्यो दृशे कुरुभाराचर्षय ॐ खरोरेधिचक्रमां कर्मिकां कर्मवासिनीं यमुदारान्तर्हिता गन्धर्वाप्सरसश्चये सर्वाहितरजनाः रक्षांसि ॐ चतुर्दं श्रां च वरदभं वपुष्का अश्रुमुखान् स्वभ्यसायेक्षोभ्यसाः ॐ उद्वेपयत्वमरुते मित्राणाममोहसि च जयाश विष्णुश्च मित्रान् जयतामिन्द्रमेदिनो ॐ प्रभ्रीणो मृदितशयां हतो मित्राण्यर्बुदे अग्निजिह्वादो महिषा जयन्तीर्यन्तु सेनया ॐ तया बुधे गणुत्तानामिन्द्रो हन्तु परं परम् अमित्राणां शचीपतिर्मामीषां मोचि कश्चन ॐ मुक्तसन्तु हृदयान्योर्ध्वा प्राणबुधीशतो शौष्कास्यमनुवर्ततामभिरां मोतमित्रिणः स्वाहा ॐ ये च धीरा ये चाधीराः पराञ्चोपधिराचये तमसा ये च तोपरातो भस्ताभिवासिनः सर्वांस्ता अर्बुदे त्वममित्रेभ्यो दृशे कुरु दारांश प्रदर्शय ॐ अर्बुदेशं सृष्टिष्ठामित्रान्नो विविध्यतां यथैषामिन्द्रवृत्रहन्मनाम शचीपते मित्राणां सहस्रशः ॐ वनस्पतिं वानस्पत्यानौषधीरुतवीरुतः गन्धर्वाप्सरसः सर्पान् देवान् पुण्यजनान् पितॄन् सर्वान् सार्बुदे त्वममित्रेभ्यो दृशे कुरु दारांश प्रदर्शय ॐ ईशाम्भो मरुतो देव आदित्यो ब्रह्मणस्पतिः ईशाम्ब इन्द्रश्चाग्निश्च
आदिते अर्बुदे तव ॐ तेषां सर्वेषामीशानामुत्तिष्ठता सम्नह्यत्वं मित्रादेव जनायूयम् इमं सङ्ग्रामं सञ्जित्य यथा लोकं वितिष्ठत्वा